आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी ओडिशा सर्वकारस्य महिला केन्द्रित प्रमुख योजनां सुभद्रा योजनाम् उद्घाटितवान्। एतदतिरिच्य श्री मोदी समस्ते देशे प्रधानमन्त्री आवास योजना ग्रामीणस्य अन्तर्गतं प्रायः 10 लक्षमितेभ्यः लाभार्थिभ्यः प्रथमं किस्त इत्याख्यं धनपुटकमपि समर्पितवान्। केन्द्रीय गृहमन्त्रिणा अमित शाहेन प्रोक्तं यत् नरेन्द्र मोदिनः सर्वकारस्य तृतीय कार्यकालस्य प्रथमेषु 100 दिनेषु राष्ट्रविकासाय 15 लक्षकोटिरूप्यकाणां विभिन्नाः आधारिक परियोजनाः प्रारब्धाः। राष्ट्रपतिः द्रौपदी मुर्मुः नवदिल्ल्यां भारतस्य 8म जलसप्ताहस्य उद्घाटनं विहितवती। अथ च जलसंरक्षणस्य कृते जनान्दोलन विधानस्य आवश्यकतायां बलं दत्तवती। दिल्ल्याः मुख्यमन्त्रिणा अरविन्द केजरीवालेन अद्य मुख्यमन्त्रिपदात् त्यागपत्रं प्रदत्तम्। आम आदमी पार्टीति दलेन दिल्ल्याः नवीन मुख्यमन्त्रित्वेन नामिता आतिशी वर्या। अपि च पेरू देशे व्यापक विशालं सस्य क्षेत्रं कृषिभूमि क्षेत्रं च वनाग्निना भस्मसात् भूतम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य ओडिशा सर्वकारस्य महिला केन्द्रितं पदक्षेपं सुभद्रा योजनया साकं भुवनेश्वर मध्ये रेलपट्टिकायाः राष्ट्रिय राजमार्ग परियोजनायाः च शुभारम्भं कृतवान्। तत्र हि बीजू पटनायक अन्ताराष्ट्रिय विमानपत्तने प्रधानमन्त्रिणः मोदिनः शुभागमने तस्य भव्यं स्वागतं समनुष्ठितम्। यत्र च आदिवासी लोकनृत्यैः ढोल इत्याख्य वाद्ययन्त्रैः च पारम्परिकरीत्या श्री मोदिनः स्वागत सपर्या सम्पादिता। श्री मोदिनः जन्मदिवसावसरे पारे सहस्रं समर्थकैः तस्य अभिनन्दनम् अभिवादनं च कृतम्। भुवनेश्वरस्य जनता मैदान प्रांगणे परियोजनानाम् उद्घाटनस्य अनन्तरं तत्र स्थितां विशालां जनशोभां सम्बोधयन् प्रधानमन्त्री प्रोदितवान् यत् 1 कोट्यधिकाः महिलाः सुभद्रा योजनायाः लाभं स्वीकर्तुं शक्नुवन्ति। श्रीमोदी प्रोदितवान् यत् राष्ट्रस्य विकासः महिलानां सहभागितायां निर्भरति। अथ च महिलानां समेधिता क्षमता ओडिशायाः विकासस्य मूल मन्त्रः भविष्यति। साथियों, कोई भी देश, कोई भी राज्य तभी आगे बढ़ता है जब उसके विकास में उसकी आधी आबादी यानी हमारी नारी शक्ति की बराबर भागीदारी होती है। इसलिए महिलाओं की उन्नति, महिलाओं का बढ़ता सामर्थ्य ये ओडिशा के विकास का मूल मंत्र होने वाला है। प्रधानमन्त्री प्रोक्तवान् यत् आरबीआई डिजिटल मुद्रा पायलट परियोजनापि अनया योजनया साकं संयोजितास्ति। एषः एतादृशः प्रथमः प्रकल्पः अस्ति। एतदतिरिच्य प्रधानमन्त्री भुवनेश्वरस्य गड़काना मध्ये एकस्यां झुग्गीति निर्धन वसतौ अपि भ्रमणं कृतवान्। तत्र हि पौरावास योजनायाः 20 लाभार्थिभिः साकं प्रधानमन्त्री सम्भाषितवान्। अत्रावसरे अमुना भणितं यत् एकस्य परिवारस्य एकया भगिन्या तस्मै पायसमपि भोजनार्थं प्रदत्तम्। तदा मोदिना प्रोक्तं यत् पायसान्न भोजन समये तेन मातुः स्मरणं कृतम्। ध्येयमस्ति यत् तत्र प्रधानमन्त्री 800-200 कोटि रूप्यकाणां रेल परियोजनानां 1000 कोटि रूप्यकतोपधिकानां रूप्यकाणां राष्ट्रिय राजमार्ग परियोजनानां चापि उद्घाटनं कृतवान्। अद्य समस्ते देशे विश्वकर्मा जयन्ती महता उल्लासेन परिपाल्यते। अस्मिन् पावने अवसरे प्रधानमन्त्रिणा श्रीमोदिना मंगलवचोभिः देशस्य नागरिकाः वर्धापिताः सन्ति। एकस्मिन् सामाजिक सञ्जालीय सन्देशे श्रीमोदिना लिखितं यत् ते सर्वे कठिन कर्मकराः, कार्मिकाः, शिल्पकाराः, रचनाकाराः, हस्तशिल्पकाराश्च नितरां प्रणम्याः अभिवाद्याः च सन्ति यै राष्ट्र निर्माणे नैजं भृशं योगदानं प्रदीयते। दिल्ल्याः मुख्यमन्त्रिणा अरविन्द केजरीवालेन अद्य मुख्यमन्त्रिपदात् त्यागपत्रं प्रदत्तम्। असौ अद्य सायं दिल्ल्याः उपराज्यपालं वीके सक्सेना वर्यं सम्मिल्य नैजं त्यागपत्रं समार्पयत्।
अथ च अत्रावसरे आम आदमी पार्टीति दलेन अद्य घोषणा कृता यत् दलस्य वरिष्ठा नेत्री आतिशी दिल्ल्याः नवीना मुख्यमन्त्री भविष्यति। अद्य नवदिल्ल्याम् आप दलस्य विधायकानाम् उपवेशनस्य अवसरे एषा आप विधायक दलस्य नेत्री प्रचितास्ति। उपवेशनस्य अनन्तरं सञ्चारमाध्यमैः साकं सम्भाषणावसरे दिल्ल्याः मन्त्री गोपाल रायः उक्तवान् यत् आगामि विधानसभा निर्वाचनं यावत् एकमतेन निर्णीतमस्ति यत् आतिशी एव मुख्यमन्त्री स्थास्यति। सञ्चारमाध्यमैः साकं सम्भाषणावसरे दिल्ल्याः नवीना मुख्यमन्त्री आतिशी दलप्रमुखं प्रति आभारभारं प्रकटयन्ती प्रोद्धितवती यत् सा कठिन परिश्रमं करिष्यति। अमुना एतदपि प्रोक्तं यत् दिल्ल्यां पूर्वतः एव प्रचाल्यमानाः लोककल्याणकर योजनाः यथावस्थमेव प्रचलिष्यन्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि श्रुतिगम्यो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मू अद्य नवदिल्ल्यां भारत मण्डपम् इति स्थाने अष्टमं भारत जल सप्ताहम् उद्घाटितवती। अस्मिन् अवसरे राष्ट्रपतिः प्रोक्तवती यत् आजादी का अमृत महोत्सव इत्यस्य अवसरे अमृत सरोवराणां निर्माणं कृतमस्ति। अनेके जलाशयाः पुनरुज्जीवीकृताः सन्ति। चतुर्दिवसीये एतस्मिन् कार्यक्रमे 40 देशानां प्रायः 4000 प्रतिनिधयः भागं ग्रहीष्यन्ति। तथा च प्रदर्शन्यां शताधिकाः प्रदर्शकाः नवाचार संस्थाः च जलक्षेत्रे स्वविचारान् प्रकटयिष्यन्ति। आजादी के अमृत महोत्सव मनाने के दौरान देश में 60,000 अमृत सरोवरों का विकास अथवा पुनरुद्धार किया गया है। ये प्रयास जल संचय की हमारी सांस्कृतिक परंपराओं से जुड़ा हुआ है। लद्दाख से लेकर केरल तक हमारे देश में जल संचय और प्रबंधन की प्रभावी पद्धतियां विद्यमान थी। हमारे प्राचीन जल प्रबंधन प्रमाणीय पर शोध होना चाहिए और आधुनिक संदर्भ में उनका व्यवहारिक उपयोग होना चाहिए। केन्द्रीय गृहमन्त्रिणा अमित शाहेन प्रोक्तं यत् नरेन्द्र मोदिनः सर्वकारस्य तृतीय कार्यकालस्य प्रथमेषु 100 दिनेषु एव 15 लक्ष कोटि रूप्यकाणां परियोजनाः प्रारब्धाः सन्ति। अनेन राष्ट्रस्य विकासे महत् योगदानं भविष्यति। नवदिल्ल्यां सञ्चारमाध्यमैः समं सम्भाषमाणः श्री शाह प्रोक्तवान् यत् प्रशासनेन आधारिक संरचना परियोजनानां कृते 3 लक्ष कोटि रूप्यकाणां घोषणा विहितास्ति, येन देशस्य आधारभूताः संरचनाः जनेभ्यः सम्यक्तया समुपपादिताः स्युः। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ः च प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः जन्मदिवसम् उपलक्ष्य अद्य तस्मै शुभाशंसाः प्रेषितवन्तौ। अस्मिन् अवसरे राष्ट्रपतिः न्यगादीत् यत् श्रीमोदी स्वप्रतिभायाः कार्यस्य च माध्यमेन देशस्य समृद्धिं प्रतिष्ठां च वर्धितवान्। राष्ट्रपतिः तस्य दीर्घं स्वस्थतामयं प्रसन्नं च जीवनं प्रार्थितवती। उपराष्ट्रपतिः अवदत् यत् दशकद्वयं यावत् स्वस्य शासनस्य माध्यमेन दशकं यावत् प्रधानमन्त्रीरूपेण च श्रीमोदी देशस्य आत्मानं जागरितवान्, अपि च देशस्य अस्य सांस्कृतिक मूल्यानाम् उद्दीपनं, सभ्यता विषयक मूल्यानां च पोषणमपि कृतवान्। विकसित भारतस्य कृते अभूतपूर्व विकास मार्गस्य दृढतया प्रवर्तनमपि श्रीमोदिना कृतम्। अस्य वर्षस्य बुकर इति पुरस्कारस्य घोषणा जाता। इदं प्राथम्येन 50 वर्षाणाम् इतिहासे सर्वाधिकाः महिलाः अस्मिन् पुरस्कारे सम्मिलिताः सन्ति इति। पेरूदेशस्य विभिन्न भागस्थेषु अरण्येषु दुरापन्नेन भीषण वह्निकाण्डेन न्यूनान्यूनाः 15 जनाः अग्निशाद्भूताः सूच्यन्ते। 300 प्रहलतोप्यधिकं सस्यं विनष्टं जातं सूच्यते। पेरू देशस्य प्रधानमन्त्री गुस्तावो इन्द्रियाजेन इत्यसौ एण्डियान अरण्यस्य, एमेजोन अरण्यस्य च समुपस्थेषु क्षेत्रेषु घास प्रांगणेषु अग्नि प्रज्वालनं निषेधितवान् अस्ति, यतोहि तत्र हि घोरेषु अरण्येषु अग्निकाण्डं द्रुतं प्रसरति इति वार्ताः।